दैवकृपा। पूर्वं पर्षियादेशे कस्मिंश्चित् ग्रामे लतीफः नाम कश्चन तरुणः आसीत्। सः अतीव अलसः मूर्खश्च आसीत्। दृढकायः सन् अपि सः कष्टेन कार्यं न करोति स्म। उदरपूरणार्थं सः भिक्षाटनं करोति स्म। केषाञ्चित् दिनानाम् अनन्तरं तस्मिन् ग्रामे तस्य अपेक्षानुगुणं भिक्षा न लब्धा। अतः इतः परम् अस्मिन् ग्रामे न भवितव्यम् इति विचिन्त्य लतीफः एकस्मिन् दिने प्रातः तस्मात् ग्रामात् प्रस्थितवान्। मध्ये मार्गं तेन कञ्चित् अरण्यं प्राप्तम्। तत्र अङ्गविहीनः कश्चित् शृगालः तेन दृष्टः। तं दृष्ट्वा लतीफः आश्चर्येण अयो विचित्रा खलु भगवतः सृष्टिः। अङ्गविहीनः एषः शृगालः अस्मिन् अरण्ये कथं जीवेत्? एषः कुतः आहारं सम्पादयेत् इति चिन्तितवान्। एतस्मिन् एव समये कश्चन व्याघ्रः कश्चित् हरिणं मारयित्वा तेन मार्गेण एव तम् आकृष्य आगतवान्। व्याघ्रं दृष्ट्वा लतीफः भयेन तत्रैव निलीय उपविष्टवान्। सः व्याघ्रः बुभुक्षानिवारणपर्यन्तं हरिणं खादित्वा अवशिष्टं मांसं तत्रैव त्यक्त्वा अग्रे गतवान्। व्याघ्रेण त्यक्तं मांसं सः अङ्गविहीनः शृगालः खादित्वा स्वबुभुक्षां निवारितवान्। एतत् सर्वं दृष्ट्वा लतीफः एकं विषयं ज्ञातवान् यत् सकलप्राणिनां पोषकः भगवान् एव अङ्गविहीनाय शृगालाय अपि समये समये आहारं कल्पयति इति। यथा शृगालाय आहारं कल्पयति सः तथैव मह्यम् अपि किमर्थम् आहारं न कल्पयेत्? इतः परम् अहम् अपि कुत्रापि भिक्षाटनं न करिष्यामि। भगवती विश्वसिमि। शृगालः इव अहम् अपि एकस्मिन् कोणे उपविशामि। प्रतिदिनं मम आहारः देवेन एव मम समीपं प्रेषणीयः इति निर्णीय सः अग्रे प्रस्थितवान्। लतीफः पार्श्वस्थं ग्रामं गत्वा तस्मिन् ग्रामे स्थितस्य यवनमन्दिरस्य पुरतः भिक्षायाचनार्थं हस्तं प्रसार्य स्थितवान्। तदा तत्रत्यः ज्येष्ठः कश्चित् तं दृष्ट्वा अत्र कोऽपि न वसति, भवान् अन्यत्र गच्छतु इति उक्तवान्। यत्र भवनं दृश्यते तत्र कोऽपि भवेत् एव खलु? यः अत्र भवति सः निर्धनानां साहाय्यं करोति एव इति तम् उक्तवान् लतीफः। तदा सः ज्येष्ठः मन्दिरे कः अस्ति इति भवान् चिन्तितवान्? तत्र सकलजीवात्मानं जन्मदाता पोषकः सर्वेश्वरः अस्ति। भवान् तस्य उपहासं मा करोतु। कृपया भवान् इतः गच्छतु इति उक्तवान्। सर्वेश्वरात् किमपि अप्राप्य मया रिक्तहस्ततया गन्तव्यं वा? यत्किमपि भवतु, भिक्षां स्वीकृत्य एव इतः गमिष्यामि इति वदन् लतीफः कस्यचित् वृक्षस्य छायायां वस्त्रं प्रसार्य, हे दीनबन्धो, भवतः अदृश्य भाण्डागारात् मह्यं प्रतिदिनम् आहारं प्रेषयतु इति भगवन्तम् उद्दिश्य वदन् तत्रैव उपविष्टवान्। लतीफः तस्मिन् ग्रामे नूतनः आसीत्, अतः तस्य द्रष्टारः एव न आसन्। केषाञ्चित् दिनानाम् अनन्तरम् आहारस्य अभावात् लतीफः नितरां कृशः जातः। शक्तिविहीनः सः आसन्नमरणः अभवत्। तस्मिन् समये प्रार्थनामन्दिरस्य गर्भगृहात् कानिचन वचनानि श्रुतानि। भोः मूर्ख, भवान् अङ्गविहीनः शृगालः इव न। आत्मनि शक्तिः अस्ति चेदपि भवान् एवं भिक्षायाचनं करोति किल? एतत् नीचकार्यम् अस्ति। कष्टेन कार्यं कृत्वा ये अन्येषां साहाय्यं कुर्वन्ति तान् एव अहम् अनुगृह्णामि, न तु अलसान् इति। एतानि वचनानि श्रुतवतः लतीफस्य लज्जा अभवत्।
अनुक्षणम् एव तस्मिन् ज्ञानोदयः अपि जातः। सः कष्टम् अनुभवन् कथञ्चित् यवनमन्दिरतः बहिः आगतवान्। तस्मात् दिनात् सः कष्टेन कार्यं कुर्वन् धनं सम्पादयन् गौरवेण जीवनं यापितवान्। कथा समाप्ता।